तदाष्टमण्डले एकान् समुद्रस्य गृह इमे अलङ्करणार्थो अक्षतानि समर्पयामि अथ पुष्पे सम्पूजयामि। ओम ऐं ह्रीं श्रीं ओम कल्याण्यै नमः ओम त्रिपुरायै नमः बालाय नमः मायाय नमः त्रिपुरसुन्दर्यै नमः सुन्दर्यै नमः सौभाग्यवत्यै नमः क्लीङ्कार्यै नमः सर्वमङ्गलाय नमः ह्रीङ्कार्यै नमः स्कन्दधन्यै नमः पराय नमः पञ्चदशाक्षर्यै नमः त्रिलोकमोहनाय नमः आधीशाय नमः सर्वेश्वर्यै नमः सर्वरूपिण्यै नमः सर्वसंख्योपिण्यै नमः पूर्णाय नमः नवमुद्रेश्वर्यै नमः शिवाय नमः अनंगकुसुमाय नमः ख्याताय नमः अनंगाय नमः भुवनेश्वर्यै नमः जप्याय नमः स्तव्याय नमः श्रुत्यै नमः नित्याय नमः नित्यकीर्णाय नमः मृतोद्भवाय नमः मोहिन्यै नमः परमाय नमः आनन्दाय नमः कामेश्यै नमः तरुण्यै नमः कलायै नमः कलावत्यै नमः भगवत्यै नमः पद्मराग किरीटिन्यै नमः सौगन्धिन्यै नमः सरित्वेन्यै नमः मन्त्रिण्यै नमः मन्त्रोपिन्यै नमः तत्त्वत्रये नमः तत्त्वमय्ये नमः सिद्धाय नमः त्रिपुरवासिन्यै नमः श्री नमः मत्ये नमः महादेव्ये नमः।